मनसा देवं नाशकं रमा वक्षोजकस्तूरी पंकमुद्रिते वक्षसं श्रियः पतिमहं वंदे श्रीवैकुण्ठनिकेतनं पंचरात्र प्रवक्तारम् आद्यं नारायणं गुरुं शुक्लांभरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये यस्यद्विरदवक्त्राद्याः पारिषद्याः परस्सतं विघ्नं निघ्नन्ति सततं विश्वक्सेनं तमाश्रये। अंदरू మీ యొక్క గోత్రములు నామధేయ నక్షత్రము మీ కుటుంబంలోని సభ్యుల యొక్క నామధేయ నక్షత్రము మనసులో ఒకసారి సంకల్పం చేయండి। సంకల్ప విధానం తెలిసిన వారు సంకల్పం చేయండి। సంకల్ప విధానం తెలియని వారు స్వామి వారిని అమ్మవారిని ప్రార్థన చేయండి। எல்லாரும் உங்களுடைய கோத்திரம் நாமதேயம் நட்சத்திரம் குடும்பத்தில் எல்லாரோடைய நாமதேய நட்சத்திரம் மனசுல ஒரு வாட்டி சங்கல்பம் பண்ணுங்கோ। சங்கல்ப விதானம் தெரிஞ்சவா சங்கல்பம் பண்ணுங்கோ। சங்கல்ப விதானம் தெரியாதவா தாயாரையும் பெருமாளையும் பிரார்த்தனை பண்ணுங்கோ। सर्वेषां भक्तजनानां क्षेमस्थैर्य विजयवीर्य अभय आयुरारोग्य ऐश्वर्य अभिवृद्ध्यर्थं धर्मार्थ काम्यमोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं मनोवाञ्छता फलसिद्ध्यर्थं राजद्वारे सर्वकार्य अनुकूलता सिद्ध्यर्थं आरोग्य दृढ़गात्र वज्रशरीराभिवृद्ध्यर्थं लोकक्षेमार्थं श्री पद्मावती श्रीनिवास कृपाकटाक्ष सिद्ध्यर्थं कल्याण महोत्सवम् आचार्य मुखेन अद्य करिष्ये सर्वं श्री वेंकटेशार्पणमस्तु। गोविंद।
निमज्जनः येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयम् तेन ब्रह्मविदो भयं भूतं ब्रह्म पुनेमहे इन्द्रः सुनेते सह मा पुनातु सोमः स्वस्त्या वरुणः समेच्य यमो राजा प्रभृताभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणेमहे गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वन्यगातु भेषजां शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। श्रियरोजानः अग्निरमृतो अभवद्वयोभिर्यदेनन्द्यौरजानयत्सुरेताः नक्तोषा सा समानसाविरो वेधापयेत् सुषुमेकज्ञसमेचे यावाक्षमा रुक्मा अन्तर्विभादिदेवा अग्न्यन्धारयन्द्रविनोदाः विश्वारूपाणि प्रतिमुञ्चते कविप्रासावेद्भद्रं द्विपदे चतुष्पदे विनाकामघ्यत्सवितावरेण्यो न प्रयाणमुषसो विराजते सुपर्णासि गरुत्माज्ञस्त्रुवृत्ते शिराः गायत्रं चक्रर्बृहद्रथन्तरे पक्षौ सोमा आत्मा छन्दाग्नस्यङ्गानि यजोऽग्नशिनामा सामादेतनोर्वामदेव्यं यज्ञायज्ञयं वच्छन्धिष्ण्या तफाः सुपर्णासि गरुत्मान् दिवं गच्छस्वपदा विष्णोक्रमोऽसि सपत्नः गायत्रं छन्दारोह पृथिवी मनुविक्रमस्व विष्णोक्रमोऽस्यभिमादिः त्रेष्ठो भञ्छन्दारोह अन्तरिक्षमनुविक्रमस्व
विष्णोक्रमस्य राते यतो हन्ता जागदञ्छन्द आरोह देवमनुविक्रामस्व विष्णोक्रमस्य शत्रो यतो हन्ता नुष्टुभञ्छन्द आरोह दिशो न विक्रामस्व अक्रन्ददग्न्यस्तनयं निवद्योक्षमा हद्वेरुदस्समञ्जन् सद्यो जज्ञानो विहेमेध्वा अख्यदारोदसे भानुना भात्यन्तः अग्नेभ्यावर्तन् अभिमानिवर्तस्वायोषा वर्चसा प्रजया धरेण संन्यामे दया अर्ह्या पोषेण अग्नेः अङ्गिरसतन्ते सन्त्वामृतः सहस्रं द उपावृताः अधा पोषस्य पोषेण पुनर्नो नष्टमाकृधि पुनर्नो तयमाकृधे पुनरोर्जानिवर्तस्व पुनरग्न इषायोषां पुनर्नः पाक्यग्नः सः सहरय्यानिवर्तस्वाग्नपिण्डस्वधारय विश्वप्स्न्याः विश्वतस्परे आत्वाहार्षमन्तरभूद्ध्रुवस्तिष्ठावे चाचलेः शास्त्वा सर्वा वाञ्छन्तो मा त्वद्राष्ट्रमदिभ्रसत् उदुत्तमं वारुणपाशमस्मदवादमं विमध्यमग्नश्राद्धाय अथा वयमादित्यो व्रते तवानागसो अदितये स्यामा अग्रे बृहन्नुषसाः मूर्ध्व अस्तान्यर्जगन्वान् तमसो ज्योतिषागात् अग्निर्भानुनारुषता स्वङ्ग आजातो विश्वा सद्मान्यप्राः अग्निशस्योजषद्वसोरन्तरिक्षसद्धोता वेदिशदते धर्द्वरोणसत् रषद्वारसदृतसद्यो ओमसदब्जागोजारतज अद्रिजारतं बृहत् सेदत्वं मातुरस्य उपस्थे विश्वान्यग्न वयुनानि विद्वान् मैनान् तपसामार्चिषाभिषोचेरन्दरस्याग्न शुक्रज्योतिर्विभाहे अन्तरग्नरुचात्वमुखाया सदने स्वे तस्यास्त्वग्नहरसातपञ्जात वेद शिवो भव शिवो भूत्वा मह्यमग्न अथो असेद शिवस्त्वं शिवा कृत्वा दिशः सर्वास्मं योनिमिहासदः दिवस्परिप्रथमं जज्ञ अग्निरस्मद्वितीयं परे जातवेदाः द्वितीयमप्सु नृमणा अजस्रनिन्धानयनञ्जरत स्वाधीः विद्माते अग्नत्रधात्रयानि विद्माते धाम बिभृता पुरुत्रां विद्माते नाम परमं गुहा यद्विद्मातमुत्सय यथा आजगन्था समुद्रे त्वां नृमणा अप्स्वन्दर्विचक्षायेद दिवो अग्नवोधन् तृतीय त्वारजसि तस्थिवाग्नस मपामुपस्थे महिषा आवर्धन् अक्रन्ददग्न्यस्तनयन् निवद्योक्षमा तेरेहद्वेरुदसमञ्जन् सद्यो जज्ञानो विहेमिद्धो अख्यदारोदसे भानुना भात्यन्तः
श्रीनामोदारो दरुणोरयेणां मनीषाणां प्रार्पणस्वमगोपा वसुसोनो सहसो अप्सुराजा विभात्यग्र उषसा मेधानः विश्वस्य केतुर्भुवनस्य गर्भ रोदसे अप्रणज्जायमानः वेलञ्च दद्रेमभिनत्परायञ्जनाय दग्निमयदञ्च पञ्च उषिक्पावको आरते स्वमेधामर्तेष्वग्निरमृतो निधाये अर्थे धूममारुषं भरभ्रदोच्छुक्रेण शोचिषाद्यामिनक्षन् दृशानो रुक्म उर्व्याव्यद्य दुर्मर्षमाय श्रियरोचानः अग्निरमृतो अभवत्पयोभिर्यदेन यौरजानयत्सुरेताः यस्ते अद्य कृणवद्भद्रशोचे भूपन्दे वघृतवन्तमग्ने प्रतन्नाय प्रतरम्बस्य अच्छाभिसुम्नन्देव भक्तैवेष्ठो आतं भजसहस्रवसेष्वग्न उग्ध उग्ध आभज शस्यमाने प्रियशौर्ये प्रियो अग्नभवात्युज्यातेन भिनददु जनित्वैः त्वामग्ने यजमाना अनद्योन् विश्वावसो दधिरेवार्याने त्वया सह द्रवेण मिच्छमाना मृजङ्गो मन्दमुसुजो विवव्रह अस्ताव्यग्निर्नराग्निशुषेवो वैश्वानर ऋषेभिः सोमा गोपाः अद्वेषेद्या वा पृथिवी हुवेमदेवा दत्तरयमस्मै सुवीरम् समेधाग्न्यन्दवस्यत घृतर्भोदयता तीर्थ्यम् आस्मन् हव्याजोतना उदत्वा विश्वे देवा अग्ने भरन्तु चित्तेभिः स नो भव शुभस्त्वग्ने सुप्रदे गोविभावसः प्रेदग्ने ज्योतिष्पाण्याशिवेभिरर्चभिष्टम् बृहद्भर्भानुभर्भासम्माहिर्गणसे तन्वाः प्रजाः अक्रन्ददग्न्यस्तनयन्निवद्योक्षमारेरेहद्वेरुद समञ्जन् सद्यो जज्ञानो विहेमिद्धो अख्यदारोदसे भानुनाभात्यन्तः प्रप्रायमग्नभारतस्य शृण्वे बृहत्सो प्रप्रायमग्नभारतस्य शृण्वे बृहत्सोर्यो नरोजते बृहत्सो अभियः पूर्वं प्रदानासु तस्थौ देवाय देव्यो अदेशे शिवानाः आपो देवे प्रदे गृह्णे भस्मै तत्स्योने क्रोणोद्भग्य स्वरथो लोके तस्मै नमन्दाञ्जनायत् स्वपत्न्यर्माते वा पुत्रं बिभृताप्स्वेनत अप्स्वग्ने सदिष्टवसौषधिरनोरुध्यसे गर्भे संजायते पुनः गर्भो अस्योषधीनां गर्भो वनस्पतीनां गर्भो विश्वस्य भूतस्यात्मे गर्भो अपामासे प्रसव्य भस्मानायोने मपश्च पृथिवीमग्ने
सज्ञासृज्य मातृभिष्टं ज्योतिष्मान् पुनरासदः पुनरासद्य सदनमपश्च पृथिवीमग्ने शेषमाधर्यधोपस्थेऽन्तरस्याग् शिवतमः पुनरोर्जानिवर्तस्व पुनरग्न इषायोष पुनर्नपाह्यग्नः सह सहरय्यानिवर्तस्वाग्न्यपिण्डस्वधारयात् विश्वप्न्या विश्वदस्परे बोधा मे अस्य वचसो यवेष्टमग्नहिष्टस्य प्रभृतस्य स्वधावः पेयदित्वा अनत्वा गृणाति वन्दारोष्टदन्वं वन्दे अग्ने सबोधिसूर्यर्मघवावसोपदे वसो दावन् योऽध्यस्मद्वेषाग्नेसि विश्वकर्मणे स्वाहा पुनस्त्वादित्या रुद्रावसवस्समिन्धतां पुनर्ब्रह्माणो वसुनेध यज्ञे धृतेन त्वं तन्वं वर्धयस्व सत्याः सन्त्व यजमानस्य कामा स्वाहा अपेदवे च सर्पततो यत्र स्थपुराणाय च नूतनाः अदाद्यमावसानं पृथिव्या अक्रन्निमं पितरो लोकमस्मै संज्ञानामसि कामधरानं मयेदे कामधरानं भस्मास्यज्ञ पुरेशमसि चितस्थपरिचिता ऊर्ध्वजत स्वयध्वम् अयज्ञ स्व अग्निर्यस्मिन् सोममिन्द्रस्वतं दधे जठरे वावसानः सहस्रयं वाजमत्यन्न सत्यज्ञसभान् संस्तोयसे जातवेदः अग्नयद्य दिविवर्च पृथिव्यां दोषदेष्वप्स्वाय जत्र येनान्तरिक्षमुर्वा तदन्तद्वेषस्य भानुरहर्नवो ऋचक्षाः अग्नेः दिवो अर्णमज्जा जगास्यच्छा देवा ओचिषे धिज्ञाये यारोचने परस्तात् सूर्यश्च याश्चावस्तादुपतिष्ठन्त आपाः पुरेष्यासो अग्नयः प्रावणेभिः सजोषसः युषन्तां यज्ञमद्रुहो नमीवा इषो महेः इलामग्नपुरुदज्ञसज्ञसनिङ्गोश्वस्वत्तमज्ञ हवामानाय साधा स्यान्न सोनस्तनयो विजावाग्ने साधे स्वमतिर्भूत्वस्मै अयं ते यो नः वृत्तियो यतो जातो अरोचथोः तञ्जानन्नग्न आरोधानो वर्धय रय्यं सितया देवतायाङ्गिरस्वध्रुवासेदा परिचितसितया देवतायाङ्गिरस्वध्रुवासेदा लोकं प्रणच्छिद्रं प्रणाथोऽसेदध्रुवा त्वं मित्रैतान्त उघाम्बरे दधामि विद्या प्रतीति तिष्ठति घृते भवति आयुः वै घृतम् अमृतं हिरण्यम् आयुः च एव अस्मै अमृतं च समीची इति दधाति चत्वारि चत्वारीति चत्वारि चत्वारि कृष्णलानि अवेतीध्यति चतुरवत्तस्येति चतुः अवत्तस्य आप्यै एकधेत्येकाधा ब्रह्मणे उपेति हरति एकधेत्येकाधा एव यजमाने आयुः दधाति
असौ आदित्यः नावीति अरोचत तस्मै देवाः प्रायश्चित्तिम् ऐच्छन् तस्मै एतम् शौर्यं चरुं निरिति अवपन् तेन एव अस्मिन् रुचम् अदधुः यः ब्रह्मवर्चस काम इति ब्रह्मवर्चस कामः स्यात् तस्मै एतं शौर्यं चरुं निरिति वपेत् अमुम् एव आदित्यम् स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चसं दधाति ब्रह्मवर्चसीति ब्रह्मवर्चसी एव भवति उभयतः रुक्मौ भवतः उभयतः एव अस्मिन् रुचं दधाति प्रयाजे प्रयाज इति प्रयाजे प्रयाजे कृष्णलं जुहोति दिग्भ्य इति दिग्भ्यः एव अस्मै ब्रह्मवर्चसमिति ब्रह्मवर्चसम् अवेति रुन्धे आग्नेयम् अष्टाकपालमित्यष्टाकपालं निरिति वपेत् सावित्रं द्वादशकपालमिति द्वादशकपालं भूम्यै चरुं यः कामयेत हिरण्यं विन्देय हिरण्यं मा उपेति नमेत् इति यत् आग्नेयः भवति आग्नेयं वै हिरण्यं यस्य एव हिरण्यं तेन एव एनत् विन्दते सावित्रः भवति सवितृप्रसूत इति सवितृप्रसूतः एव एनत् विन्दते भूम्यै चरुः भवति अस्याम् एव एनत् विन्दते उपेति एनं हिरण्यं नमति वीति वै एषः इन्द्रियेण वीर्येण ऋध्यते यः हिरण्यं विन्दते एताम् एव निरिति वपेत् हिरण्यं वित्वा न इन्द्रियेण वीर्येण वीति ऋध्यते एताम् एव निरिति वपेत् यस्य हिरण्यं नश्येत् यत् आग्नेयः भवति आग्नेयं वै हिरण्यं यस्य एव हिरण्यं तेन एव एनत् विन्दति सावित्रः भवति सवितृप्रसूत इति सवितृप्रसूतः एव एनत् विन्दति भूम्यै चरुः भवति अस्यां वै एतत् नश्यति यत् नश्यति अस्याम् एव एनत् विन्दति इन्द्रः त्वष्टुः सोमम् अभीषहेत्यभिसः अपिबत् सः विश्वं वीति आर्चत् सः इन्द्रियेण सोमपीठेनेति सोमपीठेन वीति आर्ध्यत सः यत् ऊर्ध्वम् उदवमीदित्युत् अवमीत् ते श्यामाकाः अभवन् सः प्रजापतिमिति प्रजापतिम् उपेति अधावत् तस्मै एतं सोमेन्द्रं श्यामाकं चरुं निरिति अवपत् तेन एव अस्मिन् इन्द्रियं सोमपीठमिति सोमपीठम् अदधात् वीति वै एषः इन्द्रियेण सोमपीठेनेति सोमपीठेन वीति ऋध्यते वीति वै एषः इन्द्रियेण सोमपीठेनेति सोमपीठेन ऋध्यते यः सोमं वमिति यः सोमवामीति सोमवामी स्यात् तस्मै एतं सोमेन्द्रं श्यामाकं चरुं निरिति वपेत् सोमं च एव इन्द्रं च स्वेन भागधेयेनेति भागधेयेन उपेति धावति तौ एव अस्मिन् इन्द्रियं सोमपीठमिति सोमपीठं धत्तः न इन्द्रियेण सोमपीठेनेति सोमपीठेन वीति ऋध्यते यत् सौम्यः भवति सोमपीठमिति सोमपीठम् एव अवेति रुन्धे यत् ऐन्द्रः भवति इन्द्रियं वै सोमपीठ इति सोमपीठः इन्द्रियम् एव सोमपीठमिति सोमपीठम् अवेति रुन्धे श्यामाकः भवति एषः वासः सोमः साक्षादिति सा अक्षात् एव सोमपीठमिति सोमपीठम् अवेति रुन्धे अग्नये दात्रे पुरोडाशम् अष्टाकपालमित्यष्टाकपालं निरिति वपेत् इन्द्राय प्रदात्र इति प्रादात्रे पुरोडाशम् एकादशकपालमित्येकादशकपालं पशुकाम इति पशुकामः अग्निः एव अस्मै पशून् प्रजनयतीति प्रजनयति वृद्धान् इन्द्रः प्रेति यच्छति दधि मधु घृतम् आपः धानाः भवन्ति एतत् वै पशूनां रूपं रूपेण एव पशून्
अवेति रुन्धे पञ्चगृहीतमिति पञ्चागृहीतं भवति पाङ्क्ताः हि पशवः बहुरूपमिति बहुरूपं भवति बहुरूपा इति बहुरूपाः हि पशवः समृद्ध्या इति समृद्ध्यै प्राजापत्यमिति प्राजापत्यं भवति प्राजापत्य इति प्राजापत्याः वै पशवः प्रजापतिरिति प्रजापतिः एव अस्मै पशून् प्रेति जनयति आत्मा वै पुरुषस्य मधु यत् मधु अग्नौ जुहोति आत्मानम् एव तत् यजमानः अग्नौ प्रेति दधाति पङ्क्त्यौ याज्यानुवाक्ये इति याज्या अनुवाक्ये भवतः पाङ्क्तः पुरुषः पाङ्क्ताः पशवः आत्मानम् एव मृत्योः निष्क्रियेति निःक्रिय पशून् अवेति रुन्धे देवाः वै सत्रम् आसतारुद्धिपरिमितमित्यर्धि परिमितम् यशस्कामा इति यशः कामाः तेषां सोमं राजानं यशः आर्च्छत् सः गिरिम् उदिति ऐत् तम् अग्निः अनु उदिति ऐत् तौ अग्निशोमावित्यग्नि सोमौ समिति अभवताम् तौ इन्द्रः यज्ञविभ्रष्ट इति यज्ञविभ्रष्टः अनुपरेति ऐत् तौ अब्रवीत् याजयतं मा इति तस्मै एताम् इष्टिं निरिति अवपताम् आग्नेयम् अष्टाकपालमित्यष्टाकपालम् ऐन्द्रम् एकादशकपालमित्येकादशकपालम् सौम्यं चरुं तया एव अस्मिन् तेजः इन्द्रियं ब्रह्मवर्चसमिति ब्रह्मवर्चसम् अधत्ता यः यज्ञविभ्रष्ट इति यज्ञविभ्रष्टः स्यात् तस्मै एताम् इष्टिं निरिति पपेत् आग्नेयम् अष्टाकपालमित्यष्टाकपालम् ऐन्द्रम् एकादशकपालमित्येकादशकपालम् सौम्यं चरुं यत् आग्नेयः भवति तेजः एव अस्मिन् तेन दधाति यत् ऐन्द्रः भवति इन्द्रियम् एव अस्मिन् तेन दधाति यत् सौम्यः ब्रह्मवर्चसमिति ब्रह्मवर्चसं तेन आग्नेयस्य च सौम्यस्य च ऐन्द्रे समाश्लेषयेदिति आश्लेषयेत् तेजः च एव अस्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चसं च समीची इति दधाति अग्निशोमीयमित्यग्नि सोमीयम् एकादशकपालमित्येकादशकपालम् निरिति पपेत् यं कामः न उपनमेदित्युपानमेत् आग्नेयः वै ब्राह्मणः सः सोमं पिबति स्वाम् एव देवता स्वेन भागधेयेनेति भागधेयेन उपेति धावति सा एव एनं कामेन समिति अर्धयति उपेति एनं कामः नमति अग्निशोमीयमित्यग्नि सोमीयम् अष्टाकपालमित्यष्टाकपालम् निरिति पपेत् ब्रह्मवर्चसकाम इति ब्रह्मवर्चसकामः अग्निशोमावित्यग्नि सोमौ एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति तौ एव अस्मिन् ब्रह्मवर्चसमिति ब्रह्मवर्चसं धत्तः ब्रह्मवर्चसीति ब्रह्मवर्चसी एव भवति यत् अष्टाकपाल इत्यष्टाकपालः तेन आग्नेयः यत् श्यामाकः तेन सौम्यः समृद्ध्या इति समृद्ध्यै सोमाय वाजिने श्यामाकं चरुं निरिति वपेत् यः क्लैब्यात् बिभीयात् रेतः हि वै एतस्मात् वाजिनम् अपक्रामतीत्यपक्रामति अथ एषः क्लैब्यात् बिभाय सोमम् एव वाजिनम् स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मिन् रेतः वाजिनं दधाति न क्लीबः भवति ब्राह्मणस्पत्यमिति ब्राह्मणः पत्यम् एकादशकपालमित्येकादशकपालम् निरिति वपेत् ग्रामकाम इति ग्रामकामः ब्रह्मणः पतिम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव अस्मै सजातानिति सजातान् प्रेति यच्छति ग्रामी एव भवति गणवती इति गणवती याज्यानुवाक्ये इति याज्या अनुवाक्ये भवतः सजातैरिति सजातैः एव एनम्
गणवन्तमिति गणवन्तं करोति एताम् एव निरतिपपेत् यः कामयेत ब्रह्मन् विषं वीति नाशयेयम् इति मारुति इति याज्यानुवाक्ये इति याज्या अनुवाक्ये कुर्यात् ब्रह्मन् एव विषं वीति नाशयति अर्यम्ने चरुं निरतिपपेत् सुवर्गकाम इति सुवर्गा कामः असौ वै आदित्यः अर्यमा अर्यमणम् एव स्वेन भागधेयेनेति भागाधेयेन उपेति धावति सह एव एनं सुवर्गमिति सुवहागं लोकं गमयति अर्यम्ने चरुं निरतिपपेत् यः कामयेत दानकामा इति दानकामाः मे प्रजा इति प्राजाः स्युः इति असौ वै आदित्यः अर्यमा यः खलु वै ददाति सः अर्यमा अर्यमणम् एव स्वेन भागधेयेनेति भागाधेयेन उपेति धावति सः एव अस्मै दानकामा इति दानकामाः प्रजा इति प्राजाः करोति दानकामा इति दानकामाः अस्मै प्रजा इति प्राजाः भवन्ति अर्यम्ने चरुं निरतिपपेत् यः कामयेत स्वस्ति जनताम् इयाम् इति असौ वै आदित्यः अर्यमा अर्यमणम् एव स्वेन भागधेयेनेति भागाधेयेन उपेति धावति सः एव एनं तत् गमयति यत्राजिगमिषति इन्द्रः खलु इन्द्रः वै देवानाम् आनुजावर इत्यानुजावरः आसीत् सः प्रजापतिमिति प्रजापतिम् उपेति अधावत् तस्मै एतम् ऐन्द्रम् आनुशोकमित्यानुशोकम् एकादशकपालमित्येकादशकपालं निरति अवपत् तेन एव एनम् अग्रम् देवतानां परीति अनयत् बुद्धवती इति बुद्धवती अग्रवती इत्यग्रवती याज्यानुवाक्ये इति याज्या अनुवाक्ये अकरोत् बुद्धात् एव एनम् अग्रं परीति अनयत् यः राजन्यः आनुजावर इत्यानुजावरः स्यात् तस्मै एतम् ऐन्द्रम् आनुशोकमित्यानुशोकं चरुं निरतिपपेत् इन्द्रम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव एनम् अग्रं समानानां परीति नयति बुद्धवती इति बुद्धवती अग्रवती इत्यग्रवती याज्यानुवाक्ये इति याज्या अनुवाक्ये भवतः बुद्धात् एव एनम् अग्रं परीति नयति आनुशोक इत्यानुशोकः भवति एषा हि एतस्य देवता यः आनुजावर इत्यानुजावरः समृद्ध्या इति समृद्ध्यै यः ब्राह्मणः आनुजावर इत्यानुजावरः स्यात् तस्मै एतं बार्हस्पत्यम् आनुशोकमित्यानुशोकं चरुं निरतिपपेत् बृहस्पतिम् एव स्वेन भागधेयेनेति भागधेयेन उपेति धावति सः एव एनम् अग्रं समानानां परीति नयति बुद्धवती इति बुद्धवती अग्रवती इत्यग्रवती याज्यानुवाक्ये इति याज्या अनुवाक्ये भवतः बुद्धात् एव एनम् अग्रं परीति नयति आनुशोक इत्यानुशोकः भवति एषा हि एतस्य देवता यः आनुजावर इत्यानुजावरः समृद्ध्या इति समृद्ध्यै प्रजापतेरिति प्रजापतेः त्रयस्त्रिगंशदिति त्रयः त्रिगंशत् दुहितरः आसन् ताः सोमाय राज्ञे अददात् तासां रोहिणीम् उपेति ऐत् ताः ईर्ष्यन्तीः पुनः अगच्छन् ताः अन्विति ऐत् ताः पुनः अयाचत ताः अस्मै न पुनः अददात् सः अब्रवीत् ऋतम् अमीश्वा यथा समावच्छ इति समावतेशः उपैष्यामीत्युपएष्यामि अथ ते पुनः दास्यामि इति सः ऋतम् आमीत् ताः अस्मै पुनः अददात् तासां रोहिणीम् एव उपेति ऐत् तं यक्ष्मः आर्च्छत् राजानं यक्ष्मः आरत् इति तत् राजयक्ष्मस्येति राजायक्ष्मस्य जन्म यत् पापीयान् अभवत् ॐ ज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत्
संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मादिस्तेजस्मानातपञ्जस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः
ऐततं यक्ष्मः आर्च्छत् राजानं यक्ष्मः आरत् इति तत् राजयक्ष्मस्येति राजा यक्ष्मस्य जन्म यत् पापीयान् अभवत् तत् पापयक्ष्मस्येति पापयक्ष्मस्य यत् जायाभ्यः अविन्दत् तत् जायेन्यस्य यः एवम् एतेषां यक्ष्माणां जन्म वेद न एनम् एते यक्ष्माः विन्दन्ति सः एताः एव नमस्यन् उपेति अधावत् ताः अब्रुवन् वरं वृणामहै समावच्छ इति समावत् सः एव नः उपेति अयः इति तस्मै एतम् आदित्यं चरुं नृति अवपन् तेन एव एनं पापात् श्रामात् अमुञ्चन् यः पापयक्ष्मगृहीत इति पापयक्ष्मगृहीतः स्यात् तस्मै एतम् आदित्यं चरुं नृति अपेत् आदित्यान् एव स्वेन भागधेयेनेति भाग ध्येयेन उपेति धावति ते एव एनं पापात् श्रामात् मुञ्चन्ति अमावास्यायामित्यमावास्यायां नृति वपेत् अमुम् एव एनम् आप्यायमानमित्याप्यायमानम् अनु एति प्याययति यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा